अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता। अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च। अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवे च। दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। नमः शङ्कराय च। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च। निरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च। ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च। सर्वकृत्वा।